अग्निमा विरक्षितम् अयमेषु च सर्वेषु यथा भागमवस्थितः भीष्मा एवाभिरक्षन्तु भवन्तः सर्वे एव हि तस्य सञ्जयघनशम् गुरुवृता पितामहः सिंहनादम् विनव्योच्चैः शङ्खम् दद्मौ प्रतापवान् तथा गतोपी मधुसूदना
अपि त्रैलोक्यराज्यस्य हेतो किं न महीकृते निबध्यातराष्ट्रान्ना का प्रीतिस्य जनार्दनम् पाहमेवाश्रयेदस्मान् अद्वैतानातनायिना तस्मान्ना वयम् हन्तुम् धृतराष्ट्रम् समर्थवान् स्वजनम् हि कथम् हत्वा सुखेन श्याम माधवा यद्यपि एव नश्यन्ति लोभोपनचेतसः कुलक्षया कृतम् दोषम् मित्रद्रोहे च पातकम् कथम् न ज्ञेयमस्माभिः पापा तस्मान्निवर्तितुम् कुलक्षया कृतम् दोषम् प्रपश्यन्ति जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्मा सनातनः धर्मा नश्ये कुलम् कृत्स्ना अधर्मोऽभवत् कृष्ण प्रदुष्यन्ति कुलश्रियः श्रीषु दुष्टा सुभाष्णेया जायते वर्णशङ्करणा शङ्करो नरकायैव कुलघ्नानम् कुलस्य च पतन्ति पितरो येषम् लुप्तपिण्डोदकक्रियः दोषैरेकै कुलघ्नानम् वर्णशङ्करकारकैः उषादन्ते जाति धर्मा कुलधर्मश्च शाश्वतः उत्सन्न कुलधर्माणाम् मनुष्याणाम् जनार्दन नरके नियतम् वासो भवति सुषुमा अहो भगवान्पापम् कर्तुम् व्यवस्था वयम् यद्राजसुखयोगेन अन्तम् स्मरणमुद्यताम् यदि माम प्रतीकार अशस्त्रम् शास्त्रपाणय धृतराष्ट्रारणे मन्यो तन्मे क्षेमनरम् भवे सञ्जय उवाच एवम् जगार्जुनसाङ्गे व्रतोपस्तमाविश विसृज्य सचरम् चापम् शोकसमयमानसः मद्भ्यानाम् योगशास्त्रे श्रीकृष्णार्जुनसंवादे।